विश्वतस्परि हवामहे जनेभ्यः अस्माकमस्तु केवलः इन्द्रन्नरो नेमधिता हवन्ते यत्पार्यायुनजते धियस्ताः शूरो नृषाताशवसश्च काना गोमतिव्रजे भजात्वन्नः इन्द्रियाणि शतक्रतो याते जनेषु पञ्चसु इन्द्रतानि तावृणे अनुतेदायि मह इन्द्रियाय सत्रा ते विश्वमनुवृत्रहत्ये अनुक्षत्रमनुसहो यजत्रेन्द्रदेवेभिरनुते नृषह्ये आयस्मिन् सप्तवासवास्तिष्ठन्ति स्वारुहो यथा ऋषिर्ह दीर्घश्रुत्तम इन्द्रस्य घर्मो अतिथिः आमासु पक्वमैरया सूर्यगोरोहयो दिवि घर्मन्न सामन्तपतासु वृत्तिभिर्जुष्टम् गिर्वणसे गिरः इन्द्रमिद्गाथिनो बृहदिन्द्रमर्केभिरर्किणः इन्द्रम् वाणीरनुषता गायन्ति त्वा गायत्रिणोऽर्चन्त्यर्कमर्किणः ब्रह्माणस्त्वा शतक्रतवुद्वगुंशमिव येमिरे अगुंहोमुचे प्रभरे मामनीषामोऽशिष्ठता उन्ने सुमतिम् गृणानाः इदमिन्द्रप्रतिहव्यङ्गृभाय सत्याः सन्तु यजमानस्य कामाः विवेशयन्माधिषणा जजानस्तवै पुरा पार्यादिन्द्रमह्नः अगुंहसो यत्र पीपरद्यथा नो नावेवयान्द्रमुभये हवन्ते प्रसम्राजम् प्रथममध्वराणामगुहोमुचम् वृषभै यज्ञियानाम् अपान्नपादमश्विनाहयन्तमस्मिन्नर इन्द्रियम् धत्तमोजः विन इन्द्रमृधो जहिनी चायच्छपृतन्यतः अध स्पदन्तमीङ्कृधियो अस्मागुम् अभिदासति इन्द्रक्षत्रमभिवाममोजो जायथा वृषभचर्षणीना अपानुदो जनममित्रयन्तमुरुन्देवेभ्यो अकृणोरुलोकम् मृगो न भीमः कुचरो गिरिष्ठाः परावत आजगामा परस्याः सृगगोसगोषाय पविमिन्द्रतिग्मम् विशत्रून्विमृधोऽनुद विवृत्रस्य हनूरुजा विमन्युमिन्द्रभामितो मित्रस्याभिदासतः त्रातारमिन्द्रमवितारमिन्द्रगुंहवे हवे सुहवगुं शूरमिन्द्रम् हुवेनुशक्रम् पुरुहूतमिन्द्रज्ञस्वस्ति नो मघवाधात्विन्द्रः माते अस्यागुं सहसा वन्परिष्टावघाय भूम हरिवः परादै त्रायस्वनो भृगेभिर्वरूथैस्तव प्रियासः सूरिषु स्याम अनवस्ते रथमश्वाय दक्षन्द्वष्टा वज्रम् पुरुहूतद्युमन्तम्
ब्रह्माण इन्द्रं महयन्तो अर्कैरवर्धयन्नः ये हन्तवाहो वृष्णेयत्ते वृषणो अर्कमर्चानिन्द्रग्रावाणो अदितिः सजोषाः अनश्वासो ये पवयो रथा इन्द्रेशिता अभ्यवर्तन्तदस्यून् वसन्ते नर्तुना देवाः वसवस्त्रिवृतास्तुतम् रथन्तरेण तेजसा हविरिन्द्रेवयो दधुः ग्रीष्मेण देवा ऋतुना रुद्राः पञ्चदशे स्तुतम् बृहता यशसा बलम् हविरिन्द्रेवयो दधुः वरुषाभिरुतुनादित्याः स्तोमे सप्तदशे स्तुतम् वैरूपेण विशौजसा हविरिन्द्रेवयो दधुः शारदे नर्तुना देवाः एकविकुंशर्भवस्सुतम् वैराजेन श्रियाश्रियम् हविरिन्द्रेवयो दधुः हेमन्ते नर्तुना देवाः मरुतस्त्रिणवे स्तुतम् बलेन शक्वरी सह हविरिन्द्रेवयो दधुः शैशिरे नर्तुना देवाः त्रयस्त्रिगुंशे मृतज्ञस्तुतम् सत्येन रेवतीः क्षत्रम् हविरिन्द्रेवयो दधुः यो वैताम् ब्रह्मणो वेदा अमृतेनावृताम् पुरीम् तस्मै ब्रह्म च आयुः कीर्तिम् प्रजां दधुः श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् पति वै देवी गाक गरि सिंचिन कडो घनमानी वो दरवगु पति वै देवी गाक गरि सिंचिन कडो घनमानी वो दरवगु पति గరిసించిన కడు ఘనమాని ఓ దరవకు పతివైతివి గాక గరిసించిన కడు ఘనమాని ఓ దరవకు పతివైతివి ఓ
पतिवै देवे ये Yeah.
ಮೂಲತೋನು ಕಮ್ಮನಿ ವಿಡಿ ಮೊಸಗುಯ ಜನಕಾತ್ಮಜತೋನು ಕೊಮ್ಮ ದೇವರ ತಂಡ್ರಿ ಭೂಮಿ ಶುಲ ತೋಡನು ಸಮ್ಮತ ಮುನ ತ್ಯಾಗರಾಜು ಸನ್ನುತಿಸೇಯಗಲಿ ಯೋಗವೇ ಬೊಮ್ಮ ದೇವರ ತಂಡ್ರಿ ಪರಮ
जी।